पञ्चभूतानि अगमखिलम् जगत् वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वम् च तिर्यक्षाहम् अहम् रुद्रेभिर्वसुभिश्चरामि अगमादित्यैर्विश्वदेवैः अहम् मित्रावरुणा उभोभिवर्मि अगमिन्द्राग्नि अगमश्विना उभौ अगम् सोमम् त्वट्टारम् पूषणम् भगम् दधामि अगम् विष्णुमुरुक्रमम् ब्रह्माणमुत प्रजापतिम् दधामि अगम् दधामि द्रविणम् भविष्पते सुप्राव्ये यजमानाय सुन्वते अगम् राष्ट्रे सङ्गमनी वसूनाम् चिकुदुषे प्रथमा यज्ञानाम् अगम् सुवे पितरमस्य मूर्धन्मम योनिरस्वा अन्तः समुद्रे य एवम् वेद स देवी